श्री श्रीमहासरस्वतीसहस्रनामस्तोत्रम् ध्यानम् श्रीमच्चन्दनचर्चितोज्ज्वलवपुः शुक्लाम्बरामल्लिका मालालितकुन्तला प्रविलसन् मुक्तावली शोभना सर्वज्ञाननिधान पुस्तकधरा रुद्राक्षमालाङ्किता वाग्देवी वदनाम्बुजे वसतु मे माता शुभा ॐ वाग्देव्यै नमः ओ क्लीं सरस्वते ध्यान समर्पयाद उच भगवेशन सर्वोकैकनायक कथम सरस्वती साक्षा प्रसन्ना परिन कथम दिव्या महावाण्या सतत प्रापसुदुर्लभम एतन्मत महायोगीश्वर प्रभु श्री सनत्कुम उच साधु पृष्ठ गुह्याद्गुह्यमनुत्तमम् भयानुगोपितं यत्ना दिदानीं सत्प्रकाश्यते पुरा जगतस्थावरजङ्गमम् निराभासम् सृष्ट्वा त्रैलोक्यमखिलम् वाग्भावात् तथाविधम् आधिक्याभावतः स्वस्य परमेष्ठी जगद्गुरुः दिव्यवर्षायुतं तेन तपो दुष्करमुत्तमम् ततः कदाचित् सञ्जाता सर्वार्थशोभिता अहमस्मि महाविद्या सर्ववाचामधीश्वरी मम नाम् उपदेक्षाम्यनुत्तमम् अनेन संस्तुता नित्यम् पत्नी तव भवाम्यहम् त्वया सृष्टं जगत् सर्वं वाणीयुक्तं भविष्यति इदम् रहस्यं परमम् मम नाम सहस्रकम् सर्वपापौघमनं महासारस्वतप्रदम्

शृणु यत्नेन नारद सावधानमना भूत्वा क्षणं शुद्धो मुनीश्वरः वाग्वाणी वरदा वन्द्या वरारुहा वरप्रदा वृत्तिर्वागीश्वरी वार्ता वरा वागीशवल्लभा विश्वेश्वरी विश्ववन्द्या विश्वेशप्रियकारिणि वाग्वादिनी च वाग्देवी वृद्धिदा वृद्धिकारिणी वृद्धिर्वृद्धा विषघ्नि च वृष्टिर्वृष्टिप्रदायिनि विश्व आराध्या विश्वमता विश्वधात्री विनायक विश्वशक्तिर विश्वसारा विश्वा विश्वविभावरी वेदांत वेदिनी विद्या वे वित्ता वेदत्रयात्मिका वेदज्ञ वेदजननी विश्वा विश्वविभावरी वरिण्या वांगमई वृद्धा विशिष्ट प्रियकारिणी विश्वतो वदना व्याप्त व्यापिनी व्यापकात्मिका व्यालग्नी व्यालभूषांगे वीरजा वेदनायिका वेदवेदान्तसंवेद्य वेदान्तज्ञानरूपिणी विभावरी च विक्रान्ता विश्वामित्रा विधिप्रिया वरिष्ठा विप्रकृष्टा च विप्रवर्य प्रपूजिता वेदरूपा वेदमयी वेदमूर्तिश्च वल्लभा गौरी गुणवती गोप्या गन्धर्वनगरप्रिया गुणमाता गुहान्तस्था गुरुरूपा गुरुप्रिया गिरिविद्या गानतुष्टा गायकप्रियकारिणी गायत्री गिरीशाराध्या गिर्गिरीशङ्करि गेर गिर्ग्या च गिरिरूपा गिरीश्वरी गिर्माता गणसंस्तुत्या गणनीय गुणान्विता गोढरूपा गुहा गोप्या गोरूपा गोर्गुणात्मिका गुर्वी गुर्वम्बिका गुह्या गेयजा गृहनाशिनी गृहिणी गृहतोषघ्नि गवघ्नि गुरुवत्सला गृहात्मिका गृहाराध्या गृह बाधा विनाशनी गंगागिरि सुता गम्या गजयाना गुहस्तुता गरुडासन संसेव्या गोमती गुणशालिनी शारदा शाश्वती शैवी शंकरी शंकरात्मिका श्री हि श्रवाणी शतघनीच निभानना शर्मिष्ठा समघनीच शतसाहस्त्र रूपिणी शिवा शंभु प्रिया श्रद्धा श्रुति रूपा श्रुति प्रिया सुचिष्मते शर्मकरी शुद्धिदा, शुद्धिदुद्धि शिवा शिवंकरी, शुद्धा शिव शिवात्मिका, श्रीमती श्रीमयी श्राव्याोचरा शाति शांति करी शांता शांताचार्य प्रियंक शील शीलवती, श्रीमाता शुभकारिणी, शुभवाणी शुद्ध विद्या शुद्ध चिूजिता श्रीक्रुतपाप्नी शुभाक्षी शुचिवलभा शिवे तरघ्नी शबरी श्रवणी यगुणान्विता शारी शिरी शपुष्पाभा शमनिष्ठा शमात्मिका शमन्विता शमाराध्या शितिकंठ प्रपूजिता शुद्धि शुद्धि करी श्रेष्ठा श्रुता नंता शुभा वहा सरस्वती च सर्वज्ञा सर्वसिद्धि प्रदायिनी सरस्वती च सावित्री संध्या सर्वेक्षित प्रदा सर्वार्तिग्नी सर्वमयी सर्वविद्या सर्वेश्वरी सर्वपुण्या सर्गस्थिंतकारिणी सर्वाराध्या सर्वमता सर्वदेव निषेविता सर्वैश्वर्य प्रदा सत्या सती सत्वगुणाश्रया स्वरक्रम पदाकारा सर्वदोष निषोदिनी सहस्राक्षी सहस्रास्या सहस्र पद संयुता सहस्र हस्ता सहस्र गुणालंकृत विग्रह सहस्र शीर्षा सद्रूपा स्वधा स्वाहा सुधा भेदिनी सेव्या सर्वलोके सर्वलोकैकपूजिता स्तुत्या स्तुतिमयी साध्या सवित्री प्रियकारिणी संशयच्छेदिनी सांख्या विद्या संख्या सदीश्वरी सिद्धिदा सिद्धि संपूज्या सर्व सिद्धि सर्वज्ञा सर्वशक्तिश्च सर्व संपत् सर्वा शुभग्नी सुखदा सुखा संविश्वरूपिणी सर्वा संभीषणी सर्व जगत् तथा सर्वशुभदा सर्वमङ्गला सर्वमन्त्रमयी सर्वतीर्थपुण्यफलप्रदा सर्वपुण्यमयी पुण्यमयि सर्वव्याधिग्नि सर्वकामदा सर्वविघ्नहरि सर्ववन्दिता सर्वमङ्गला सर्वमन्त्रकरी सर्वलक्ष्मीः सर्वगुणान्विता सुप्रभा सर्वदा सुप्रभाम्बा सर्वा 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 सिद्धमातृका सिद्धमाता सिद्धविद्या सिद्धिशि सिद्धरूपिणि सुरूपिणि सुखमयि सेवकप्रियकारिणि स्वामिनी सर्वदा सेव्या स्थूल सूक्ष्मापराम्बिका साररूपा सरोरूपा सत्यभूता समाश्रया सिता सिता सरोजाक्षी सरोजा सनवल्लभा सरोरुहाभा सर्वाङ्गी सुरेन्द्रादिप्रपूजिता महादेवी महेशानी महासारस्वतप्रदा महासरस्वती मुक्ता मुक्तिदा मलनाशिनी महेश्वरी महानन्दा महामन्त्रमयि मही महालक्ष्मीर्महाविद्या माता मन्दरवासिनि मन्त्रगम्या मन्त्रमता महामन्त्रफलप्रदा महामुक्तिनित्या महा महासिद्धिप्रदायिनी महासिद्धा महामाता महदाकारसंयुता महामहेश्वरि मूर्तिर् मोक्षदा मणिभूषणा मेनकामानि मान्या मृत्युघ्नी मेरुरूपिणि मदिराक्षी मदावासा मखरूपा मखेश्वरि महामोहा महामाया मातृणां मूर्ध्नि संस्थिता महापुण्यामुदा वासा महासम्पत्प्रदायिनि महाशान्तिप्रदायिनी महा महा मुनिस्तुता मोहहन्त्रि माधवी माधवप्रिया मा महादेव संस्तुत्या महिषी गणपूजिता मृष्टान्नदा च माहेन्द्रि महेन्द्रपददायिनि मतिरमतिप्रदा मेधा मर्त्यलोकनिवासिनि मुख्या महानिवासा च महाभाग्यजनाश्रिताप्रदायिनि मेध्या महा वेगवतिभा महा महा महति महादेव प्रियङ्करि महापोषा महर्द्धिश्च मुक्ताः रविभूषणा माणिक्यभूषणा मन्त्रा मुख्यचन्द्रार्धशेखरा मनोरूपा मनः शुद्धिः मन शुद्धि प्रदाय महाकारुण्य संपूर्ण मनो न मन मुक्तिदा मुक्तभूषणा भूषण मनोन्मनी महास्थूला महाक्रदु फल प्रदा महानसा महा महामेधा महामोदा महेश्वरी मालाधरी महोपाया महातीर्थ फलप्रदा महामंगल संपूर्णा महादारिद्र्यनाशिनी महामखा महामेघा महाकाली महाप्रिया महाभूषा महादेहा महारागी मुदालया भूरिदा भाग्यदा भोग्य भोग्यदा भोगदायिनी भवानी भूतिदा भूतिहे भूमेर भूमिसुनायिका भूतधात्री भयहरि भक्त सारस्वत भूग्ते प्रदा भुक्तिर प्रदा भिके भक्तिर भक्ति प्रदायिनी भक्त सायुज्यदा भक्त स्वर्गदा भक्त राज्यदा भागीरथी भवाराध्या भाग्यसज्जनपूजिता सज्जन भवस्तुत्या भानुमति भवसागर तारिणी भूतिर भूषा च भूतेशी हाललोचन पूजिता भूता भव्या भविष्या च भव भवात्मिका बाधा पहारिणी बंधु रूपा भुवन च भक्त भक्तार्तिशमनि भाग्या भोगदान कृतोद्यमा भुजङ्गभूषणा भीमा भीमाक्षि भीमरूपिणि भाविनी भ्रातृरूपा च भारती भवनायिका भाषा भैरवी भैरवप्रिया भूतिर्भासित सर्वाङ्गी भूतिदा भूतिनायिका भास्वती भगमाला च भिक्षा दान कृतोद्यमा भिक्षुरूपा भक्तिकरि भक्तलक्ष्मीप्रदायिनि भ्रान्तिघ्नाभ्रान्तिरूपा च भूतिदा भूतिकारिणि भिक्षणीया भिक्षुमता भाग्यवृष्टिगोचरा भोगमोक्षफलप्रदा भोगश्रान्ता भाग्यवती भक्ता घोगविनाशिनी ब्राह्मी ब्रह्मस्वरूपा च बृहती ब्रह्मवल्लभा ब्रह्मदा ब्रह्ममाता च ब्रह्माणि ब्रह्मदायिनि ब्रह्मेशि ब्रह्मसंस्तुत्या ब्रह्मविद्या बुधप्रिया बालेन्दु शेखरा बाला बलि पूजा कर प्रिया बलदा बिंदु रूपा बाल सूर्य सम प्रभा ब्रह्म रूपा ब्रह्म मई मंडल मध्यगा ब्रह्मी बुद्धिदा बुद्धिर बुद्धि रूपा बुधेश्वरी बंध क्षय करी बाध नाशनी बंधु रूपिणी बिंदुआलया बिंदु भूषा बिंदुनाद समन्विता बीज रूपा बीज माता ब्रह्मण्या ब्रह्मकारिणि बहुरूपा बलवती ब्रह्मविद्या ब्रह्माण्डाधिपवल्लभाविष्णुरूपा च ब्रह्मविष्णवीशसंस्थिता बुद्धिरूपा बुधीशानी बन्धिबन्धविमोचनी अक्षमालाक्षराकाराक्षराक्षरफलप्रदा अनन्तानन्द सुखदा नन्तचन्द्रनिभानना अनन्तमहिमा घोरा नन्त गम्भीरसंमिता अदृष्टादृष्टदानन्ता दृष्टभाग्यफलप्रदा अरुन्धत्यव्ययी नाथायुता अनेकभूषणा दृश्या नेक, अनेक नेक लेखनिषेविता अनन्तानन्त सुखदा घोरा घोरस्वरूपिणी अशेष देवतारूपा मृतरूपा मृतेश्वरी अनवद्यानेकहस्तानेक माणिक्यभूषणा अनेकविघ्नसंहर्त्रि ह्यनेकाभरणान्विता अविद्याज्ञानसंहर्त्रि ह्यविद्याजालनाशिनी अभिरूपानवद्याङ्गी ह्यप्रतर्क्यगतिप्रदा अकलङ्काररूपिणी च ह्यनुग्रहपरायणा अम्बरस्थाम्बरमयाम्बर मालाम्बुजेक्षणा अम्बिकाब्जकराब्जस्थां सुमत्यं सुशतान्विता अम्बुजानवराखण्डा अम्बुजास नमः प्रिया अजरामरसं सेव्या जरसे वितपद्युगा अतुलार्थप्रदार्थैक्याभयान्विता अनाथवन्त अम्बुजाक्षम्बुरुम्बो जातो अखण्डात्वमरस्तुत्या मरनायकपूजिता अजेयात्वसङ्काशा ज्ञाननाशिन्यभीष्टदा अक्ताघनेना चास्त्री श्री ह्यलक्ष्मीनाशिनी तथा अनन्तसारानन्त श्री रणन्तविधिपूजिता अभीष्टामर्त्यसम्पूज्य ह्यस्तो विवर्जिता आस्तिकस्वान्तस्त्रवती तथा अस्खलत्यस्खलद्रूपादायिनी अस्खलसिद्धिदानन्दा अम्बुजातामरनायिका अमेयाशेषपापज्ञा शयसारस्वतप्रदा जया जयन्ती जयदा जन्मकर्म विवर्जिता जगत्प्रिया जगन्माता जगदीश्वरवल्लभा जातिर जया जिता मित्रा जप्या जपन जीवनी जीवन लया जीवाख्या जीवधारिणी जहन विद्या जपवती जाति प्रदा जनार्दन प्रिय करे या जगस्थिता जगज्येष्ठा जगन माया जीवन त्राण कारिणी जीवा तुलतिका जीव जन्मी जन्मनि जाड्य विध्वंसन करी जगद्यो निर्जयात्मिका जगदानंद जननी जंबूश जलजीक्षण जयंती जंग्रहाप्या जप कर्त प्रिय जप कृत्त्पर्त जपकृत्फलदाय जपुष्प्रख्या जप कुसुम धारिणी जननी जन्मरहितता ज्योतिर्वृत्दाय जटाजूटन चंद्राध जगत सृष्टि करी तथा जगत प्राण करी जाड्य ध्वंस कर त्रिजयेश्वरी जगत बीजा जयावासा वासा जन्म भूर जन्म नाशिनी जन्मांतरहिता जयत्री जगत दो निर्जपात्मिका जय लक्षण संपूर्ण जय दान कृतोद्यमा जम्भराद्यादि संस्तुत्या जंभारी फलदायिनी जगत त्रयहिता हिता ज्येष्ठा जगत त्रय, त्रय वंश करी जगत त्रयांबा जगती ज्वाला ज्वालितलोचना ज्वालिनी ज्वलन्ति ज्वलनात्मिका जिता जलजस्था जपाराध्या जनमङ्गलकारिणि कामिनि कामरूपा च काम्या कामप्रदायिनि कमौलि कामदा काम कर्त्री क्रतुकर्मफलप्रदा कृतघ्नग्ने क्रियारूपा कार्यकारणरूपिणि कञ्जाक्षी करुणारूपा केवला मरसेविता कल्याणकारिणि कान्ता कान्तिदा कान्तिरूपिणि कमला कमला वासा कमलोत्पलमालिनी च कल्याणि कान्तिः कामेशवल्लभा कामेश्वरी कमलिनी कामदा कामबन्धिनि कामधेनुः काञ्चनाक्षि काञ्चनाभा कला निधिः क्रियाकीर्तिकरी कीर्तिः क्रतुश्रेष्ठा कृतेश्वरी क्रतु सर्व क्रिया स्तुत्या क्रतु कृत प्रियकारिणी क्लेश नाश कर्मदा कर्म बंधिनी कर्म बंध हरि कृष्टा कलम अग्नि कंचलो चना कर्म कृष्टा कलम अग्नि चना कंदर्प जननी कांता करुणा करुणावती क्लिंकारिणी कृपा कारा कृपा सिंधु कृपावती करुणाद्रा कीर्ति करी कलमश अग्नि क्रिया करी क्रिया शक्ति ही काम कमलोत्पलगंधिनी कला कलावती कूर्मी कूटस्था कंज कालिका कलमशग्नीचा कमनी यजटान्विता कर पद्मा कराभीष्ट प्रदा क्रतुफल कौशिकी कोशदा काव्या कर्त्री कोशिश्वरी कृषा कूर्मयाना कल्पलता कालकूट विनाशिनी कल्पोध्यानवती कल्पवनस्था कल्पकारिनी कदंब कुसुमा भासा प्रिया कदम्बोध्यानमध्यस्था कीर्तिदा कीर्तिभूषणा कुलमाता कुलावासा कुलाचारप्रियङ्करि कुलनाथा कामकला कलानाथा कलेश्वरीष्पाभा कपर्दस्थितचन्द्रिका कवित्वदा काव्यमाता कविमाता कलाप्रदा तरुणी तरुणी ताता ताराधिपसमानना तृप्तिस्तृप्तिप्रदा तर्क्या तपनी तापिनी तथा तर्पणी तीर्थरूपा च त्रिदशा त्रिदशेश्वरी त्रिदिवेशी त्रिजननी त्रिमाता त्र्यम्बकेश्वरी त्रिपुरा त्रिपुरे त्र्यम्बका त्रिपुराम्बिका no त्रिपुरश्रीस्त्रयिरूपा त्रयीवेद्या त्रयीश्वरी त्रयन्तवेदिनी ताम्रा तयहारिणी तमालसदृशी त्राता तरुणादित्यसन्निभा त्रैलोक्यव्यापिनी तृप्ता तृप्तिकृत्तवरूपिणी तु त्रैलोक्यसंस्तुत्या त्रिगुणा त्रिगुणेश्वरी त्रिपुरघ्नि त्रिमाता च त्र्यम्बका त्रिगुणान्विता तृष्णाच्छेदकरी तृप्ता तीक्ष्णातीक्ष्णस्वरूपिणि तुला तुलादिरहिता तत्तद्ब्रह्मस्वरूपिणि त्राणकर्त्री त्रिपावग्नि त्रिपदा त्रिदशान्विता तथ्या त्रिशक्तिस्त्रिपदा तुर्या त्रैलोक्यसुन्दरी तेजस्करि त्रिमूर्त्याद्या तेजोरूपा त्रिधामता त्रिचक्रकर्त्री त्रिभगा तुर्यातितफलप्रदा तेजस्विनी तापहारितापोपल्लवनाशिनि तेजो गर्भा तपः सारा त्रिपुरारिप्रियङ्करि तन्वी तापसंस्तुष्टा तपनां ता गजभीतिनु त्रिलोचना त्रिमार्गा च तृतीया त्रिदशस्तुता त्रिसुन्दरी त्रिपथगा तुरीयपददायिनी शुभाशुभावती शान्ता शान्तिदाशुभदायिनी शीतलाशूलिनी शीता श्रीमती च शुभान्विता योगसिद्धिप्रदा योग्या यज्ञेन परिपूजिता यज्ञा यज्ञमयि यक्षि यक्षिणी यक्षिवल्लभा यज्ञप्रिया यग्य यज्ञपूज्या यज्ञतुष्टायमस्तुता यामिनीयप्रभायाम्या यजनीयायशष्करी यज्ञकर्तृ यज्ञरूपा यशोदा यज्ञसंस्तुता यज्ञेशि यज्ञफलदा योगयो निरयजुस्तुता यमि सेव्या यमाराध्या यमि पूज्या यमीश्वरी योगिनी योगरूपा च योगकर्तृप्रियङ्करि योगयुक्ता योगमयि योगयोगीश्वराम्बिका योगज्ञानमयी योनिष्टाङ्गयोगता यन्त्रिताघोगसंहारा यमलोकनिवारिणि यष्टिव्यष्टिसंस्तुत्या यमाध्यष्टाङ्गयोगयु योगीश्वरी योगमाता योगसिद्धा च योगदा योगारूढा योगमयि योगरूपा यन्त्ररूपा च यन्त्रस्था यंत्र पूज्या च यंत्रिता युगकर्तृ युगमयी युगधर्म विवर्जिता यमुना यमिनी याम्या यमुना जलमध्यगा यातात यात प्रशमनी यातना क्रतावासा योगी वंद्यादस्विणी या योगक्षेमी यावद अक्षरमात्रिका यत्त पद मयी यदा यथेरी यत्तदीया यक्षवन्द्या यद् विद्या यतिसंस्तुता यावद् विद्यामयी यावद् विद्या बृन्द यावद, सुवन्दिता योगी योगी योगीवर्यकरि योगी वन्द्या योगीमाता योगीशफलदायिनी यक्षवन्द्या यक्षपूज्या यक्षराजसुपूजिता यज्ञरूपा यज्ञतुष्टा यायजूकस्वरूपिणि यन्त्राराध्या यन्त्रमध्यायन्त्रकर्तृप्रियंकरि यन्त्रारूढा यन्त्रपूज्या योगिध्यानपरायणा यजनीया यमस्तुत्या योगयुक्ताय शस्करि योगबद्धायतिस्तुत्या योगज्ञा योगनायके योगिज्ञानप्रदायक्षि यमबाधाविनाशिनि योगिकाम्यप्रदात्री च योगिमोक्षप्रदायिनि इति नाम्नां सरस्वत्याः सहस्रं समुदीरितं मन्त्रात्मकं महागोप्यं महासारस्वतप्रदम् यह पठे शुणुयाद भक्तिया त्रिकालम साधक पुमान सर्व विद्या निधि साक्षात स सा एव भवति ध्रुवम लभते संपद सर्वा पुत्र पौत्रादि संयुता मूकोपि सर्व विद्यासु चतुर्मुख इवा पर भूत्वा प्राप्नोति साध्यम अन्ते धातुर मुनीश्वर सर्व मंत्रमयम सर्व विद्या मान फल प्रदम महाकवित्वदं पुंसाम महासिद्धि प्रदायकम चिन्न महा सततं। वानी नाम नाम। ते श्री स्कन्दपुराणान्तर्गत सनत्कुमार संहितायां नारद सनत्कुमारसंवादि सरस्वती सहस्रनामस्तोत्र श्रीमहासरस्वत्यर्पणमस्तु ॐ क्लीं महासरस्वत्यै नमः